अग्निजिह्वामनवासूरचक्षसोऽग्स्वेनो देवावसागमन्या भद्रं कर्णैः शृणुयाम देवा भद्रं पश्येमाक्षवृक्षजत्राः स्थिरैरङ्गैस्तुवागंसस्तनोभ्रुवसीमहि देवहितं जदायुः शतमिन्नो शरदौ वन्ति देवाजत्रानसग्राजरसन्तनूनां पुत्रासौ जत्र पितरौ भवन्ति मानो मध्यारीरिकदायुर्गन्तो आदित्यद्योरादितिरन्तरिक्षमदितिर्माता सविता सपुत्रः विश्वे देवादितिः पञ्चजना आदितिर्जातमादितिर्जातद्वौमा। ॐ द्यौः शान्तिरन्तरिक्षगं शान्तिः पृथिवी शान्तिरापः शान्तिरोगदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्ति ब्रह्म शान्तिः सर्वं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि यतो यतः समीयसे ततो नो अभयं करो षण्णः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुशान्तिर्भवतु। श्रीमन्महागणाधिपतये नमः। लक्ष्मीनारायणाभ्यां नमः। उमामहेश्वराभ्यां नमः। वाणीहिरण्यगर्भाभ्यां नमः। शचीपुरन्दराभ्यो नमः। इष्टदेवताभ्यो नमः। कुलदेवताभ्यो नमः। ग्रामदेवताभ्यो नमः। स्थानदेवताभ्यो नमः। प्रधानदेवताभ्यो नमः। सर्वेभ्यो देवेभ्यो नमः। सर्वेभ्यो ब्राह्मणेभ्यो नमः। एतत् कर्म प्रधानदेवता श्री प्राण पुरुषोत्तमाय नमः। साम्ब सदाशिवाय नमः। अथ सर्वदेव नमस्कृत्य हाथ जोड़ के नमस्कार करें। ॐ सुमुखस्य एकदन्तस्य कपिलो गजकर्णकः लम्बोदरस्य विकटो विघ्ननाशो विनायकः धूम्रकेतर्गणाध्यक्षो बालचन्द्रो गजाननः द्वादशैतानि नामानि या पठे शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे सङ्कटस्यैव विघ्नस्तस्य न जायते। शुक्लां वरदनं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। नवसिद्ध्यर्थ पूजितो या सुरासुरैः सर्वविघ्नहरस्तस्मै गणाधिपतये नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वाधिसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तुते। तदेव लग्नो सुदिनो तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपते ते स्मरामि। लाभस्तेषां जयस्तेषां कुतस्तेषां पराजयः येषां इन्दिवरश्यामो हृदयस्थो जनार्दनः। यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूत ध्रुवानीतरमतरमम। अनन्याश्चिन्तयन्तो मां ये जना परिभासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। स्मृति सकलकल्याणं भाजनं यत्र जायते पुरुषमतं नित्यं भजामि शरणं हरिम्। सर्वेश्वरम्बकार्येषु त्रयस्तभुवनेश्वरः देवादसन्तनाशुद्ध्यं ब्रह्महेश जनार्दनः। विश्वे सम्मागमटण्डं दण्डपाणिं च भैरवं वन्दे काशिगुहं गङ्गां भवानी मणिकर्णिका। वक्रतुण्डमहाकाय कोटिसूर्यसमप्रभः निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुदेवो महेश्वरः गुरु साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं।